नानू भगवद्गीतेया 12ನೇ ಅಧ್ಯಾಯ ಭಕ್ತಿಯೋಗವನ್ನು કંಠಪಾಠ ಹೇಳುತ್ತಿದ್ದೇನೆ ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೇ ನಮಃ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾತದ್ವಾದಶೋತ್ಯಾಯಃ ಅರ್ಜುನ ವಾಚ ಏವಂ ಸತತಯ ताये ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मया वेश्य मनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततममताः ये त्वक्षरमनिर्दिश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलन् ध्रुवं सन्नियमेन्द्रियत्घ्रामं सर्वत्र समबु तयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसा अव्यक्ता, अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मान् ध्यायन्तौपासते तेषामहं समुद्धर्ता प्रत्युसंसारसागरात् भवामि न चिरात् पार्था मय्यावेशितचेतसाम् मय्येव मन आदस्त्वा मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरः अभ्यासयोगेन ततो मामिच्छाप्तुन्दनिञ्जय अभ्यासेप्यसमर्थोऽसि परमो भव मदर्थमपि कर्माणि कुर्वन्सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुमद्योगमाश्रितः सर्वकर्मफलत्यागन् ततः कुरु श्रेयो हि ज्ञानमभ्यासा विशिष्यते ध्यानात् कर्मफलत्यागश्चागश्चान्तिरपनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते क्षयः यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षुचिदक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न ऋष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागीभक्तिमान्यः प्रियः समशत्रौ च मित्रे च तदामानापमानयो शीतोष्णसुखदुःखेषु समःसङ्गविवर्जितः तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो येन केनचित् मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धदानामत्परमा भक्तास्तेऽतीव मे प्रिया ॐ तत्सति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु